श्रीगुरुप्रार्थना गुरुब्रह्मा गुरुविष्णुः गुरुदेवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः श्रीविघ्नेश्वर षोडशनामस्तोत्रम् सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्डसूर्पकर्णो हेरम्बस्कन्दपूर्वजः श्रीसुब्रह्मण्यश्लोकम् वल्लीसदेवसेनेश भक्तपालनतत्परा दरहासमुखाम्भोज सुब्रह्मण्य नमोऽस्तु ते श्रीकुजग्रहश्लोकम् अङ्गारकः शक्तिधरो लोहितांगो धरासुतः कुमारो मङ्गलो भौमो महाकायोधनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायते क्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेमकुण्डलीग्रहनायकः श्रीकुलदेवताभ्यो नमः श्रीग्रामदेवताभ्यो नमः श्रीगृहदेवताभ्यो नमः श्रीष्ठदेवताभ्यो नमः श्रीक्षेत्रदेवताभ्यो नमः श्री रुक्मिणी श्रीरुक्मिणीसन्देशः प्रारम्भः श्रीगौरीशङ्करुलप्रार्थना नम्मिति नामनम्बुन सनातनुलैन युमामहेशुलन् मिम्मुन् बुराणदम्पतुल मेलु भजिन्तुन्गदम्मा मेटिपेदम्मा दयाम्बुरासिवि गदम्मा हरिं बतिञ्जेयुमम्मा निम्मिन वारिकेन्नटिके नाशमुले दुगदम् महीश्वरी श्रीरुक्मिण्युवाच श्रुत्वा गुणान् भुवनसुन्दरशृण्वताम् ते निर्विश्य कर्णविवरैर्हरतोऽङ्गतापम् रूपम् दृसां दृसिमतामखिलार्दलाभम् विशति चित्तमपत्रपं मे का त्वा मुकुन्द महती कुलशीलरूपा विद्यावयो द्रविणधामभिरात्मतुल्यम् धीरापतिं कुलवती न वृणीतकन्या तन्मे भवान् खलु वृतः पतिरङ्गजाय मात्मार्पितश्च भवतोऽत्र विभो विधेहि मा चैद्याराद। चैद्याराद् गोमायुवन्मृगपतेर्बलिमम्बुजाक्षा पूर्तेष्टदत्तनियमो व्रत देवविप्रा गुर्वर्चनादिभिरलम् भगवान् परेशः आराधितो यदि गदाग्रज एत्यपाणिम् गृह्णातु मेन दमघोष सुतादयोऽन्ये स्वोभाविनी त्वमजितो द्वहने विदर्भान् गुप् समेत्य पृतना पतिभिः परीतः निर्मध्य चैद्य मगधेन्द्र बलम् प्रसह्य मां राक्षसेन विधिनो द्वह वीर्य शुल्काम् मनिहत्य बन्धूम् स्वामुद्वहे कथमिति प्रवदाम्युपायम् पूर्वे द्युरस्ति महती कुलदेवयात्रा यस्याम् बहिर्नववधूर्गिरिजामुपेयात् यस्याङ्घ्रिपङ्कज स्नपनं स्नपनम् महन्तो वाञ्छन्त्युमापतिरिवात्मतमोपहत्यै यह्यम्बुजाक्षनलभेय भवत्प्रसादम् जह्यामसून्व्रत कृसां चत स्यात् ब्राह्मणमुवाच इत्येते गुह्यसन्देशा मया हृताः विमृश्य कर्तुं यच्छात्रा क्रियताम् तदनन्तरम् इति श्रीरुक्मिणीसन्देशः समाप्तः धायिने పరమాత్మనే రుక్మిణీ పరియేత్రే సబలయాస్తు మంగళం దేశం క్షేమంగా ఉండాలి ధర్మం రక్షింపబడాలి